प्रसन्नाङ्गरागं प्रभाकाञ्चनाङ्गं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रम् भजे पावनं भावनानित्यवासं भजे बालभानुं प्रभाचारुभासम् भजे चन्द्रिका कुन्दमन्दारहासं भजे सन्ततं रामभूपालदासम् भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षम् भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षम् कृताभीलनादं क्षितिक्षिप्तपादं घनक्रान्तभृङ्गं कटिस्थोरुजङ्घम् वियद्व्याप्तकेशं भुजाश्लेषितास्मं जयश्रीसमेतं भजे रामदूतम् चलद्वालघातं भ्रमच्चक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डम् महासिंहनादाद्विशीर्णत्रिलोकं भजे आञ्जनेयं प्रभुं वज्रकायम् रणे भीषणे मेघनादे सनादे सरोषे समारोपिते मित्रमुख्ये खगानां घनानां सुराणां च मार्गे नतं तं वहं तं हनुमन्तमीडे कनद्रत्नजम्भारिदम्भोळिधारं कनद्दन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूताधिवासं रणक्षोणिदक्षं भजे पिङ्गळाक्षम् महाग्राहपीडा महोत्पातपीडा महारोगपीडा महातीव्रपीडा हरत्यासुते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियो यः सुधासिन्धुमुल्लङ्घ्य नाथोग्रदीप्तः सुधा चौषधीस्ता प्रगुप्तप्रभावः षडद्रोणशैलस्य सारेण सेतुं विना भूस्वयं कः समर्थः कपीन्द्रः निरातङ्कमाविश्य लङ्कां विसङ्गो भवानेव सीतातिशोकापहारी समुद्रान्तरङ्गादिरौद्रं विनिद्रम् विलङ्घ्योरुजङ्घस्तुता मर्त्यसङ्घः रमानाथ रामः क्षमानाथ रामः अशोकेन शोकं विहाय प्रहर्षम् वनान्तर्घनं जीवनं दानवानं विपाट्य प्रहर्षात् हनूमान् त्वमेव जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे दयाळो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मातृसे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामर्त्यकार्याय
परिचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गळाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजङ्गप्रयातं प्रभाते प्रदोषेऽपि वाचार्थरात्रेऽपि मर्त्यः पठन्नस्नतोऽपि प्रमुक्ताघजालः सदा सर्वदा रामभक्तिं प्रयाति प्रसन्नाङ्गरागं प्रभाकाञ्चनाङ्गं जगद्भीतिशौर्यं तुषाराद्रिधैर्यम् तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रम् भजे पावनं भावनानित्यवासम् भजे बालभानं प्रभाचारुभासम् भजे चन्द्रिकाकुन्दमन्दारहासम् भजे सन्ततं रामभूपालदासम् भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षम् भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षम् कृताभीलनादं क्षितिक्षिप्तपादं घनक्रान्तभृङ्गं कटिस्थोरुजङ्घम् वियद्व्याप्तकेशं भुजाश्लेषितास्मम् जयश्रीसमेतं भजे रामदूतम् चलद्वालघातं भ्रमच्चक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डम् महासिंहनादाद्विशीर्णत्रिलोकं भजे आञ्जनेयं प्रभुं वज्रकायम् रणे भीषणे मेघनादे सनादे सरोषे समारोपिते मित्रमुख्ये खगानां घनानां सुराणां च मार्गे नतं तं वहं तं हनुमन्तमीडे कनद्रत्नजम्भारिदम्भोळिधारं कनद्दन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूताधिवासं रणक्षोणिदक्षं भजे पिङ्गळाक्षम् महाग्राहपीडा महोत्पातपीडा महारोगपीडा महातीव्रपीडा हरत्यासुते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियो यः सुधासिन्धुमुल्लङ्घ्य नाथोग्रदीप्तः सुधा चौषधीस्था प्रगुप्तप्रभावः षडद्रोणशैलस्य सारेण सेतुं विना भूस्वयं कः समर्थः कपीन्द्रः निरातङ्कमाविश्य लङ्कां विसम्पो भवानेव सीतातिशोकापहारी समुद्रान्तरङ्गादिरौद्रं विनिद्रम् विलङ्घ्योरुजङ्घस्तुता मर्त्यसङ्घः रमानाधरामः क्षमानाधरामः अशोकेन शोकं विहाय प्रहर्षम् वनान्तर्घनं जीवनं दानवानं विपाट्य प्रहर्षात् हनुमान् त्वमेव जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापे भवत्
निजं राघवस्य कथं ज्ञायते मातृसे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गळाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजङ्गप्रयातं प्रभाते प्रदोषेऽपि वाचार्थरात्रेऽपि मर्त्यः पठन्नस्नतोऽपि प्रमुक्ताघजालः सदा सर्वदा रामभक्तिं प्रयाति प्रसन्नाङ्गरागं प्रभाकाञ्चनाङ्गं जगद्भीतिशौर्यं तुषाराद्रिधैर्यम् तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रम् भजे पावनं भावनानित्यवासम् भजे बालभानुं प्रभाचारुभासम् भजे चन्द्रिकाकुन्दमन्दारहासम् भजे सन्ततं रामभूपालदासम् भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षम् भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षम् कृताभीलनादं क्षितिक्षिप्तपादं घनक्रान्तभृङ्गं कटिस्थोरुजङ्घम् वियद्व्याप्तकेशं भुजाश्लेषितास्मम् जयश्रीसमेतं भजे रामदूतम् चलद्वालघातं भ्रमच्चक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डम् महासिंहनादाद्विशीर्णत्रिलोकं भजे आञ्जनेयं प्रभुं वज्रकायम् रणे भीषणे मेघनादे सनादे सरोषे समारोपिते मित्रमुख्ये खगानां घनानां सुराणां च मार्गे नतं तं वहं तं हनुमन्तमीडे कनद्रत्नजम्भारिदम्भोळिधारं कनद्दन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूताधिवासं रणक्षोणिदक्षं भजे पिङ्गळाक्षम् महाग्राहपीडा महोत्पातपीडा महारोगपीडा महातीव्रपीडा हरत्यासुते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियो यः सुधा सिन्धुमुल्लङ्घ्य नाथोग्रदीप्तः सुधा चौषधीस्ता प्रगुप्तप्रभावः षडद्रोणशैलस्य सारेण सेतुं विना भूस्वयं कः समर्थः कपीन्द्रः निरातङ्कमाविश्य लङ्कां विसङ्गो भवानेव सीतातिशोकापहारी समुद्रान्तरङ्गादिरौद्रं विनिद्रम्
क्षमानाधरामः क्षमानाधरामः अशोकेन शोकं विहाय प्रहर्षम् वनान्तर्घनं जीवनं दानवानं विपाट्य प्रहर्षात् हनूमान् त्वमेव जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे दयाळो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मातृसे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गळाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजङ्गप्रयातं प्रभाते प्रदोषेऽपि वाचाथ रात्रेऽपि मर्त्यः पठन्नस्नतोऽपि प्रमुक्ताघजालः सदा सर्वदा रामभक्तिं प्रयाति प्रसन्नाङ्गरागं प्रभाकाञ्चनाङ्गं जगद्भीतिशौर्यं तुषाराद्रिधैर्यम् तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रम् भजे पावनं भावनानित्यवासम् भजे बालभानुं प्रभाचारुभासम् भजे चन्द्रिकाकुन्दमन्दारहासम् भजे सन्ततं रामभूपालदासम् भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षम् भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षम् कृताभीलनादं क्षितिक्षिप्तपादम् घनक्रान्तभृङ्गं कटिस्थोरुजङ्घम् वियद्व्याप्तकेशं भुजाश्लेषितास्मम् जय श्रीसमेतं भजे रामदूतम् चलद्वालघातं भ्रमच्चक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डम् महासिंहनादाद्विशीर्णत्रिलोकं भजे आञ्जनेयं प्रभुं वज्रकायम् रणे भीषणे मेघनादे सनाधे सरोषे समारोपिते मित्रमुख्ये खगानां घनानां सुराणां च मार्गे नतं तं वहं तं हनुमन्तमीडे कनद्रत्नजम्भारिदम्भोळिधारं कनद्दन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूताधिवासं रणक्षोणिदक्षं भजे पिङ्गळाक्षम् महाग्राहपीडा महोत्पातपीडा महारोगपीडा महातीव्रपीडा
सिन्धुमुल्लङ्घ्य नाथोग्रदीप्तः सुधा चौषधीस्ता प्रगुप्तप्रभावः षडद्रोणशैलस्य सारेण सेतुं विना भू स्वयं कः समर्थः कपीन्द्रः निरातङ्कमाविश्य लङ्कां विसङ्गो भवानेव सीतातिशोकापहारी समुद्रान्तरङ्गादिरौद्रं विनिद्रम् विलङ्घ्योरुजङ्घस्तुता मर्त्यसङ्घः रमानाधरामः क्षमानाधरामः अशोकेन शोकं विहाय प्रहर्षम् वनान्तर्घनं जीवनं दानवानं विपाट्य प्रहर्षात् हनूमान् त्वमेव जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे दयाळो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मातृसे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गळाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजङ्गप्रयातं प्रभाते प्रदोषेऽपि वाचार्थरात्रेऽपि मर्त्यः पठन्नस्नतोऽपि प्रमुक्ताघजालः सदा सर्वदा रामभक्तिं प्रयाति प्रसन्नाङ्गरागं प्रभाकाञ्चनाङ्गं जगद्भीतिशौर्यं तुषाराद्रिधैर्यम् तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रम् भजे पावनं भावनानित्यवासम् भजे बालभानुं प्रभाचारुभासम् भजे चन्द्रिकाकुन्दमन्दारहासम् भजे सन्ततं रामभूपालदासम् भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षम् भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षम् कृताभीलनादं क्षितिक्षिप्तपादम् घनक्रान्तभृङ्गं कटिस्थोरुजङ्घम् वियद्व्याप्तकेशं भुजाश्लेषितास्मम् जयश्रीसमेतं भजे रामदूतम् चलद्वालघातं भ्रमच्चक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डम् महासिंहनादाद्विशीर्णत्रिलोकं भजे आञ्जनेयं प्रभुं वज्रकायम् रणे भीषणे मेघनादे सनादे सरोषे समारोपिते मित्रमुख्ये
वारिदम्भोळिधारं कनद्दन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूताधिवासं रणक्षोणिदक्षं भजे पिङ्गळाक्षम् महाग्राहपीडा महोत्पातपीडा महारोगपीडा महातीव्रपीडा हरत्यासुते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियो यः सुधा सिन्धुमुल्लङ्घ्य नाथोग्रदीप्तः सुधा चौषधीस्ता प्रगुप्तप्रभावः षडद्रोणशैलस्य सारेण सेतुं विना भूस्वयं कः समर्थः कपीन्द्रः निरातङ्कमाविश्य लङ्कां विसङ्गो भवानेव सीतातिशोकापहारी समुद्रान्तरङ्गादिरौद्रं विनिद्रम् विलङ्घ्योरुजङ्घस्तुता मर्त्यसङ्घः रमानाधरामः क्षमानाधरामः अशोकेन शोकं विहाय प्रहर्षम् वनान्तर्घनं जीवनं दानवानं विपाट्य प्रहर्षात् हनूमान् त्वमेव जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे दयाळो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मातृसे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गळाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजङ्गप्रयातं प्रभाते प्रदोषेऽपि वाचार्थरात्रेऽपि मर्त्यः पठन्नस्नतोऽपि प्रमुक्ताघजालः सदा सर्वदा रामभक्तिं प्रयाति प्रसन्नाङ्गरागं प्रभाकाञ्चनाङ्गं जगद्भीतिशौर्यं तुषाराद्रिधैर्यम् तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रम् भजे पावनं भावनानित्यवासम् भजे बालभानं प्रभाचारुभासम् भजे चन्द्रिकाकुन्दमन्दारहासम् भजे सन्ततं रामभूपालदासम् भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षम् भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षम् कृताभीलनादं क्षितिक्षिप्तपादम् घनक्रान्तभृङ्गं कटिस्थोरुजङ्घम्
भुजाश्लेषिता स्म जयश्री समेतं भजे रामदूतम् चलद्वालघातं भ्रमच्चक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डम् महासिंहनादाद्विशीर्णत्रिलोकं भजे आञ्जनेयं प्रभुं वज्रकायम् रणे भीषणे मेघनादे सनादे सरोषे समारोपिते मित्रमुख्ये खगानां घनानां सुराणां च मार्गे नतं तं वहं तं हनुमन्तमीडे कनद्रत्नजम्भारिदम्भोळिधारं कनद्दन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूताधिवासं रणक्षोणिदक्षं भजे पिङ्गळाक्षम् महाग्राहपीडा महोत्पातपीडा महारोगपीडा महातीव्रपीडा हरत्यासुते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियो यः सुधा सिन्धुमुल्लङ्घ्य नाथोग्रदीप्तः सुधा चौषधीस्ता प्रगुप्तप्रभावः षडद्रोणशैलस्य सारेण सेतुं विना भूस्वयं कः समर्थः कपीन्द्रः निरातङ्कमाविश्य लङ्कां विसङ्गो भवानेव सीतातिशोकापहारी समुद्रान्तरङ्गादिरौद्रं विनिद्रम् विलङ्घ्योरुजङ्घस्तुता मर्त्यसङ्घः रमानाधरामः क्षमानाधरामः अशोकेन शोकं विहाय प्रहर्षम् वनान्तर्घनं जीवनं दानवानं विपाट्य प्रहर्षात् हनूमान् त्वमेव जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे दयाळो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मातृसे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गळाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजङ्गप्रयातं प्रभाते प्रदोषेऽपि वाचार्थरात्रेऽपि मर्त्यः पठन्नस्नतोऽपि प्रमुक्ताघजालः सदा सर्वदा रामभक्तिं प्रयाति प्रसन्नाङ्गरागं प्रभाकाञ्चनाङ्गं जगद्भीतिशौर्यं तुषाराद्रिधैर्यम् तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रम् भजे
भजे पावनं भावनानित्यवासं भजे बालभानुं प्रभाचारुभासम् भजे चन्द्रिका कुन्दमन्दारहासम् भजे सन्ततं रामभूपालदासम् भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षम् भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षम् कृताभीलनादं क्षितिक्षिप्तपादम् घनक्रान्तभृङ्गं कटिस्थोरुजङ्घम् वियद्व्याप्तकेशं भुजाश्लेषितास्मं जयश्रीसमेतं भजे रामदूतम् चलद्वालघातं भ्रमच्चक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डम् महासिंहनादाद्विशीर्णत्रिलोकं भजे आञ्जनेयं प्रभुं वज्रकायम् रणे भीषणे मेघनादे सनादे सरोषे समारोपिते मित्रमुख्ये खगानां घनानां सुराणां च मार्गे नतं तं वहं तं हनुमन्तमीडे कनद्रत्नजम्भारिदम्भोळिधारं कनद्दन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूताधिवासं रणक्षोणिदक्षं भजे पिङ्गळाक्षम् महाग्राहपीडा महोत्पातपीडा महारोगपीडा महातीव्रपीडा हरत्यासुते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियो यः सुधासिन्धुमुल्लङ्घ्य नाथोग्रदीप्तः सुधा चौषधीस्ता प्रगुप्तप्रभावः षडद्रोणशैलस्य सारेण सेतुं विना भूस्वयं कः समर्थः कपीन्द्रः निरातङ्कमाविश्य लङ्कां विसङ्गो भवानेव सीतातिशोकापहारी समुद्रान्तरङ्गादिरौद्रं विनिद्रम् विलङ्घ्योरुजङ्घस्तुता मर्त्यसङ्घः रमानाथ रामः क्षमानाथ रामः अशोकेन शोकं विहाय प्रहर्षम् वनान्तर्घनं जीवनं दानवानं विपाट्य प्रहर्षात् हनूमान् त्वमेव जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे दयाळो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मातृसे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं
नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यम् हनुमद्भुजङ्गप्रयातं प्रभाते प्रदोषेऽपि वाचाथ रात्रेऽपि मर्त्यः पठन्नस्नतोऽपि प्रमुक्ताघजालः सदा सर्वदा रामभक्तिं प्रयाति।